ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मे नमः ॐ दुर्गे स्मृताः हर्षिभीतिमशेषजन्तोः स्वस्थे स्मृता मतीमतीव शुभां ददासि ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो मावह। दारिद्र्यदुःखभयहारिणिका वदन्या सर्वोपकारकरणाय सदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं लक्ष्मे नमः ॐ दुर्गे स्मृता अरिषीभितिमशेषजन्तोः स्वस्थे स्मृता मतिमतीव शुभं ददासिः ॐ तां आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयम् ं पुरुषानहं वदन्या वदन्यासरोपकारकरणाय तदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मे नमः ॐ दुर्गे स्मृता हर्षि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ वष्पूर्वां रथमध्यां हस्तिना प्रबोधिनीं देवी देवीमुपहवे ीर्मादेवीजुषतां दारिद्र्यदुःखभयहारिणिका वदन्या सर्वोपकारकरणाय तदार्धचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मे नमः ॐ दुर्गे स्मृता हर्षिभीतिमशेषजन्तोः स्वस्थे स्मृता मतीमतीव शुभां ददासि ॐ कां सुस्मितां हिण्यप्राकारामार्दां जनन्तीं तृप्तां तर्पयन्तीं पद्मे स्थिता पद्मवर्णा सामीहोपहव्ये श्रियं दारिद्र्यदुःखभयहारिणीका पदन्या स्वरूपकारकरणाय तदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ दुर्गे स्मृता हर्षि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ चन्द्रां प्रभासां यशसां ज्वलन्ती श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनिमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे दारिद्र्यदुःखभयहारिणीका वदन्या सर्वोपकारकरणाय ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः महा। ॐ दुर्गे स्मृता हरिषीभीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददाशीः ॐ <Sess> आदित्यवर्णे तप्सोधिजातो वनस्पतिस्तवृक्षोत बिल्वाः तस्य फलानि तप्सानुदन्तु मायान्तरायाश्च बाह्यामलक्ष्मीः दारिद्र्यदुःखभयहारिणीका वदन्या सर्वोपकारकरणाय तदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ दुर्गे स्मृता हर्षि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेस्मिन् कीर्तिं वृद्धिं ददातु मे दारिद्र्यदुःखभयहारिणिका पदन्या स्वोपकारकरणाय सदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ दुर्गे स्मृता हर्षीभीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ शुक्तिपासां मलां ज्येष्ठां लक्ष्मीं नाशाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुदमे ग्रहात् दारिद्र्यदुःखभयहारिणीकात्पदन्या सर्वोपकारकरणाय सदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ दुर्गे स्मृता हर्षि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ गन्धद्वारां दुरादर्शां नित्यपृष्टां करिषिणीं ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं दारिद्रदुःखभयहारिणी का वदन्या सर्वोपकारकरणाय सदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ दुर्गे स्मृता हर्षिभीतिमशेषजन्तोः हस्ते स्मृता मतिमतीव शुभां ददासिः ॐ मनसः काममाकुतिं वाचा सत्यमसी पशूनां रूपमनशं मही श्रीं यशाः सर्वोपकारकरणाय तदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ दुर्गे स्मृता हर्षि भीतिमशे च जन्तोः स्वस्ते स्मृता मतिमतीव शुभाहं ददासिः ॐ कर्दमेना प्रजाभूता मयि सम्भव कर्दमवासे मे कुले मातरं पद्ममालिनीं दारिद्रदुःखभयहारिणीकात्पदन्या सर्वोपकारकरणाय तदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ दुर्गे स्मृता हर्षि भीतिमशेषजन्तोः स्वस्ते स्मृता मतीमतीव शुभां ददासिः ॐ आपा सुजन्तोत्निग्धानी किक्लितवश मे गृहे निचदेवी मातरं श्रियं वासय मे कुलेः दारिद्र्यदुःखभयहारिणिका वदन्या सर्वोपकारकरणाय सदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ दुर्गे स्मृता हरिषिभीतिमशेषजन्तोः हस्ते स्मृता मतिमतीव शुभाहं ददासिः ॐ आर्द्रां या कर्णीयष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह दारिद्र्यदुःखभयहारिणीका वदन्या सर्वोपकारकरणाय तदार्दचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ दुर्गे स्मृता हरिषी भीतिमशेषजन्तोः स्वस्ते स्मृता मतीमतीव शुभां ददासिः ॐ आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो मावह दारिद्र्यदुःखभयहारिणीका वदन्या वदन्यासर्वोपकारकरणाय सदार्धचित्ताः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम हरसी भिती जन्तो मती मतीव ददासी ही। ओम लक्ष्मी नमः ॐ दुर्गे स्मृता हर्षि भीतिमशेषजन्तोः स्वस्ते स्मृता मतीमतीव शुभां ददासीः ॐ तां व जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्यो विन्देयं पुरुषानहम् दारिद्र्यदुःखभयहारिणीकात्पदन्यासरोपकारकरणाय तदार्दचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ दुर्गे स्मृता हर्षि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ यः सुची प्रयतो भूत्वा भूयादाज्मन्महं सुक्तं पञ्चदशर्च श्रीकामा सततं जपेत् दारिद्र्यदुःखभयहारिणिका पदन्या सर्वोपकारकरणाय सदार्दचिता ओम ह्रीं श्री कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्रीं महालक्ष्मी नम श्री महालक्ष्मी अर्पणमस्तो आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व वा नवीन व्हिडिओसाठी बेल ऐकून प्रेस करा धन्यवाद